विघ्नते च नमःखिलते च प्रखिलते च नमो वक्तिकेभ्यो देवानागुहृदयेभ्यो नमो दीक्षिणकेभ्यो नमो विचिन्वत्तेभ्यो नमः निर्हतेभ्यो नमः मीवत्केभ्यः द्रापे अम्बसस्पते दरिद्रह्णीनलोहिता येषाम् पुरुषाणाम् येषाम् पशूनाम् माभेर्मारोमो येषाम् किञ्चनाममत या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो अमृतजीवसे इमागुम् रुद्राय तवसे कपर्दिने शरद्वीराय प्रवरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्पम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वयस्कृतिक्षयद्वीराय नमसा विधेमते यक्षम् च योऽश्यमरुणाय जे पिता तदश्यामतमरुद्रप्रणीतौ